श्रीलक्ष्मीनरसिंहस्तोत्रशतनामस्तोत्रम् नरसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवस्थम्भजो क्षोग्रलोचनः रौद्रसर्वाद्भुतश्रीमां योगानन्दस्ति विक्रमः हरिः कोलाहलचक्री विजयी जयवर्धनः पञ्चाननपरब्रह्म घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वाला महाप्रभुः निटलाक्षसहस्राक्ष दुर्निरीक्षप्रतापनः महाद्रंष्टायुधप्राज्ञश्चण्डकोऽपि सदा शिवः हिरण्यकश्यपध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रो सुभद्रकः कराळो विकराळस्य विकर्ता सर्वकर्तुकः संसमानुश्रीलोकात्मा ईश सर्वेश्वरो भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरस्वर वनमाली वरप्रदः विश्वामरोद्भुतो भव्य श्रीविष्णुः पुरुषोत्तमः अनगास्त्रो नकाशस्त्र नकास्त्रस्य सूर्यज्योतिसुरेश्वरः सहस्रभागो सर्वज्ञो सर्वसिद्धिप्रदायकः वज्रदंष्टो वज्रणको महानन्द परं तपः सर्वमन्त्रैकरूपस्य सर्वयन्त्रविधारण परं तपः सर्वयन्त्रविधारणः सर्वमन्त्रैकरूपस्य सर्वयन्त्रविधारणः सर्वतन्त्रात्मको व्यक्तो सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतस्थो शरणागतवत्सलः उदारकीर्ति पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रये प्रपूज्य स भगवान् परमेश्वरः श्रीवत्साङ्कश्रीनिवासो जगद्वापी जगन्मयः जगत्पालो जगन्नाथो महाकायोधिरूपभृत् परमात्मा परं ज्योति निर्गुणस्यनुकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नमष्टोत्तरं शतं त्रिसञ्जम्य पठेत् भक्त्या सर्वाभीष्टमवाप्नुयात्। स्वस्ति। जय श्रीराम।